नमस्कार। एकदा दश बालकः स्नानाय नदीम् अगच्छत्। ते नदी चले चिरं स्नानम् अकुर्वन्। ततः ते तीर्त्वा पारं गताः। तदा तेषां नायकः अपृच्छत्, अपि सर्वे बालकः नदीम् उत्तीर्णाः। तदा कश्चित् बालकः अगम्यत्। एकः, द्वौ, त्रयः, चत्वारः, पञ्च, षट्, सप्त, अष्टो, नव इति। सः स्वं न अगम्यत्। अतः सः अवदत्, नव एव सन्ति, दशमः न अस्ति। अपरः अपि बालकः पुनः अन्यान् बालकान् अगम्यत्। तदा अपि नव एव आसन्। अतः ते निश्चयं कुर्वन् यत् दशमः नद्यां मग्नः। ते दुःखितः तूष्णीम् अतिष्ठन्। तदा कश्चित् पथिकः तत्र अगच्छत्। सः तान् बालकान् दुःखितान् दृष्ट्वा अपृच्छत्। बालकः, युष्माकं दुःखस्य कारणं किम्? बालकानां नायकः अकथयत्, वयं दश बालकः स्नातुम् आगतः, इदानीं नव एव स्मः, एकः नद्यां मग्नः इति। पथिकः तान् अगणयत्। तत्र दश बालकः एव आसन्। सः नायकम् आदिदश दशत्, त्वं बालकान् गण्य। सः तु नव बालकान् एव अगण्यत्। तदा पथिकः अवदत्, दशमः त्वम् असि इति। तत् श्रुत्वा प्रहिष्टः भूत्वा सर्वे गृहम् अगच्छन्। धन्यवादम्। सब्सक्राइब, लाइक, शेयर एंड कमेंट।